अथ लक्ष्मीसहस्रे वक्षस्थलावस्थानस्तबकः श्रये शेषाचलमणेः शार्ङ्गिणो हृदयङ्गमाम् अनुकम्पामिवाकम्पः अम्बामम्बुजवासिनी श्रये शेषाचलमणेः शार्ङ्गिणो हृदयङ्गमाम् अनुकम्पामिवाकम्पाम् अम्बामम्बुजवासिनी कल्याणदिव्यकरुणादिगुणाम्बुराशे काङ्क्षाधिकाभ्युदयदायि कटाक्षलेशे भद्राय दैत्यजिते पुरस्कृत नित्यवासे भक्तिस्थिरेण मनसा भवतीम् उपासे नालीक सम्भव भवादि सुराभिवाद्ये नानाविध अकृतक वाङ्मय मौलिवेद्ये पाथोधिपुत्रि पतिवक्षसि नित्यहृद्ये भान्तिमनन्यशरणो भवतीं प्रपद्ये शय्यागृहं तव पिता जगतां नियन्तु भ्राता दृगे क इतरः पुनरङ्गभूषा वक्षस्यमुष्य वरदे त्वमवस्थिता तते वाल्लभ्यमम्ब भवदीयम् अनन्यलभ्यम् भ्रातुर्विधोर्वसु समृद्ध्यसहेषु पद्मेषु आस्ते रमेति अपयशः प्रशमाय नूनम् सोदर्यकौस्तुभ शुभावहम् अब्धिकन्ये वक्षस्त्वमावहसि वक्षस्त्वमावससि वेङ्कटनायकस्य भगवतः प्रतिघो हृदि मास्मभूत् समुदय वृजिनेषु जनेष्विति अवहिता जगदम्बहितायनः हृदयमेव हरेरधितिष्ठसि फणिशैलपते त्वमिन्दिरे भवसि प्राणसमेति साम्प्रतम् अमुना भवति यतः स्वयम् हृदये प्राणपदे निवेशिता
उरगद्रिपते रुरस्थलस्था कमले तद्गलशङ्खगर्भमुक्तैः श्रुतिहारमः सुरस्रवन्ती सलिलैरम्ब त्वदाभिषिच्यसे त्वम् कुमारि क्षीराब्धेः कुसुमसुकुमाराङ्गि भवती नवं पद्मं पद्म मृदिमरमणीयं विजहति शरण्ये स्त्रातुं नः शरकिणघनं कौस्तुभशिला कठोरं गाढोरः श्रयसि कृपया कैटभरिपोः श्रीवत्साङ्कं चिरतरमुरसीमगोष्ठं मुरारेः अध्यासीनाम् अनघहरितो द्वारकान्त्या अभिरामं कल्याणि त्वां सुलभममृतं संश्रितानां दुहानां क्षीरां बोधे समुदितवतीं ब्रूमहे कामधेनुं विश्वातीतो जयति वृद्धि न ह्रासदे वासुदेवः पद्मे तस्याप्युपरि महिमा भासते तावकीनः क्षेत्रज्ञानां हृदयमनिशम् कञ्जनाभोधिषेते तस्यापि त्वं हृदि हृत्तमो राजसे राजसे यति वीक्षन्ते ये वेङ्कटक्ष्माभृदिन्दोः सूरस्थाने शोभमानमिह त्वाम् दुग्धोदन्वत् पुत्रि दिव्यं पदं ते सूरस्थानं हन्तभित्वा विशन्ति बलिवसु मोष प्रहर्षापि उच्चोरस्थलमुपेत्य कमले त्वम् अस्माकमपथगानाम् हरसे चिरकालसञ्चितानर्थानि शशिरेखा भवती च श्रीरब्ब
ते रुद्गते तयोरद्या धारयति कृष्णमन्तः कृष्णेनान्तस्तु धार्यते चर्मा वनमालायामुषिताम् विश्वविभोः भुजतमाल विटपान्त कामपि कनकलताम् त्वाम् कलशाकूपार कन्यके मन्ये परम तुलसीतमनघे वनमालाप्तं सुलक्ष्मणाकलितम् कलयसि सद्रूपयुतम् कमले वक्षो हरेर्महारामम् दृष्टात्मप्रतिबिम्बितेषु मणिषु द्रागिन्दिरेम मभूते अन्तस्तेष्वबलान्तरस्थितिधिया कोपस्तवेत्यच्युतः शङ्कोन्मेष कथा पथा पतितम् संत्यक्त रत्नान्तरः तं त्वत्सोदरमेव कौस्तुभमणिं धत्ते भुजा भ्यन्तरे सस्नेहपूर्तिः उदितत्रिदशोपसेवः दीप्तो हरेरुरसि देवि तवेष्टगेः अस्माकमान्तरतमः प्रशमय्य मुक्तेः मार्गं प्रकाशयतु कौस्तुभरत्नदीपः सरसिजनिलयापि वैभवेन स्फुरसि निरेनसि महानसे मुनीनाम् उरसि मुररिपोः उपोढहारे शिरसि च देवि गिराम् पुरातनीनाम् शुभश्रीवत्साङ्कम् शुचिरुचिरहारम् मुररिपोः कमालाभं वक्षः तरलवनमाला सुरभिलम्
परिष्कुर्वाणां त्वां भवजलधिशोषाय कलये जगन् मातः प्रातः सन जलज दायाद वदनाम् प्राचीनवाक्परिषदाम् परतत्त्वचिन्ताम् व्याळेन्द्रभूधरपतिः व्यपने तु कामः कान्तो बिभर्ति भवतीम् कलशाब्धिकन्ये भूषाविशेषमिव देवी भुजान्तरे स्वभावादुन्मील वकुलसुमनः कोमलतनोः तव क्लेशाशङ्काकुलितहृदयेनापि हरिणा त्वदाक्रान्ते हन्त व्युदसितुमुरस्यम्बपुलकाः न शक्यन्ते पद्मे न खलु सुलभः कण्टकजयः निरत्ययम् नीलमहो निधानम् कान्तं मुकुन्दं इन्दिरे त्वम् निरञ्जनैरेव जनैर्गृहीतम् वीक्ष्य वक्षसि रक्षितुं किम् जननि पुष्यसि तामरसंपदम् वितनुषे च न तामरसंपदम् परमुरस्फुरणप्रतिरोधिनम् परमुरस्फुरणं नयसेद्भुतम् यदि नाम विष्णुवक्ष क्षणमत्यक्षः क्षमामयि रमे त्वम् आगस्विनस्तदानः नैवारक्षिष्यति ऊष्मलो नाथः हृदये कमलदला त्वत्पदलाक्षीय लक्ष्म भवतीं च दधदूष्मलोऽपि कृष्णोऽपि अधिकारुण्यं वहत्यहि गिरीश हृदये
कमलदलाक्षी त्वत्पदलाक्षीय लक्ष्म भवतीं च दधदूष्मलोपि कृष्णोपि अधिकारुण्यं वहत्यहि गिरीशः इति आत्रेयश्रीवेङ्कटार्यदीक्षितस्य कृतिषु लक्ष्मीसहस्रे वक्षस्थलावस्थानसबकः तृतीयः सम्पूर्णः।